ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। श्रीमद्भागवत महापुराणं प्रथमस्कन्ध अथ प्रथमोऽध्यायः। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु तेने ब्रह्महृदायादि कवये मुह्यन्ति यत्सूरयो तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मः प्रोज्यतकैतपोत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तुशब्दं तापत्रयोन्मूलनं। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वर सद्योरद्यपरुद्यते त्रिकृतिभिः शुश्रूषभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखाद अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुविभावुकाः। नैमिषे निमिषक्षेत्रे ऋषयः सौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासत। त एकदा तु मुनयः प्रातरुहतो ताग्नयः सत्कृतं सुदमासीनं प्रप्रच्छुरिदमादरात् ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यान्यत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूतः परावरविदो विदुः। वेत्थं तं सौम्य तत्सर्वं तत्त्वतस्तदनुग्रहात् ब्रूयो स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसा यस्मिन् भवता यद्विनिश्चितं पुंसमेकान्त श्रेयस्तन्न संसतुमर्हसि। प्रायेणाल्पायुषः सभ्यकलावस्मिन् युगे जना मन्दा समन्दमतयो मन्दभाग्यायुपद्रुताः। भूरिणी भूरि कर्माणि श्रोतव्यानि विभागशातः साधोत्र यत्सारं समुद्धृत्य मनीषया ब्रूहि न श्रद्दधानानां येनात्मा सम्प्रसीदति। सूतजानासि भद्रं ते भगवान् सततां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणानाम् अरिष्यङ्गानुवर्णितं यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्न संसृतिं घोरां यन्नामपशो गृह्णन् ततः सद्य विमुच्येत यद्बिभेति स्वयं भयम् यत्पादसंश्रया सूत मुनयः प्रशमायनाः सद्यः पुनन्त्यपस्पृष्टा स्वरधुन्या पुनसेव्या को वा भगवतस्तस्य पुण्यश्लोकेड्यकर्मणः शुद्धकामो न शृणुयाद् यशः कलिमलापहं तस्य कर्माण्यदाराणि परिगीतानि सूरिभिः। ब्रूहि न श्रद्दधानानां लीलया दहतः कलाथाख्याय हरेर्धीमन् अवतारकथा शुभा लीलाविदतस्वेरम् ईश्वरस्यात्ममाया वयं तु न वितर्प्याम उत्तमश्लोकविक्रमे यशृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे कृतवान् किल वीर्याणि सह रामेण केशव अतिमर्त्यानि भगवान् गूढ़ः कपटमानसः कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीनादीर्घसत्रेण कथायां सक्षणा हरे त्वं न सन्दर्शितो धात्रा दुस्तरं न स्थितिर्षतां कलिं सत्त्वहरं पुंसां करुणधारयवार्णवं। ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठामधुनेपेत नोपेतो धर्मः कहं शरणं गतः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषोपाख्याने प्रथमोऽध्यायः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय श्रीगोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय। द्वितीयोऽध्यायः। श्रीव्यासुवाच इति सम्प्रश्नसंघ्नष्टो विप्राणां रोमहर्षणे प्रतिपूज्यं च तेषां प्रवक्तुमुपचक्रमे सूतवाच यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकमध्यात्मदीपमतितितीर्षतां तमोन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मुनयः साधुपृष्ठोऽयं भवद्भिर्लोकमङ्गलं यत्कृतः कृष्णसंप्रश्नो येनात्मा सुप्रसीदति स वै पुंसां परो धर्मो यतो भक्तिरथोक्षये अहेतुक्यप्रतिहता ययात्मा संप्रसीदति। वासुदेवे भगवती भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यं ज्ञानं च यदहेतुकम् धर्मः संष्ठितं पुंसां विश्वक्सेन कथाय सुयः नोत्पादयेद्यदि रतिं श्रम एव हि केवलं धर्मस्य विवर्गस्य नार्थोऽर्थायोपकल्पते नार्थस्य धर्मैकान्तस्य कामलाभाय हि स्मृतः कामस्येन्द्रियप्रीतिर्लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यश्चेह कर्मभिः वदन्ति तत्त्वस्त्वविदस्तत्त्वं यज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवान् इति शब्दते। तत्श्रद्दधाना मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया अतः पुंभिर्द्वयश्रेष्ठा वर्णाश्रम विभागस्य सुनिष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणं तस्मादेकेन मनसा भगवान् सत्वतां पथि श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यस्य नित्यदा। यदनुध्यासना युक्ता कर्मग्रन्थिनवन्दनं छन्दन्ति गोविदास्तस्य को न कुर्यात् कथारतिम्
शुश्रूषो श्रद्धानस्य वासुदेवकथारुचिः स्यान्महत्सेवया विप्रः पुण्यतीर्थनिषेवणात् शृण्वतां स्वकथां कृष्णपुण्यश्रवणकीर्तनयद्यन्त्यस्थोऽपि अभद्राणि विधुनोति सुहत्सदां नष्टप्रायेषु भद्रेषु नित्यं भागवतसेवया भगवत्तमश्लोके भक्तिर्भवति नष्टिकी तदा रजस्तमोभावः कामलोभादयाश्रये चेतयेतिरनाबद्धं स्थितं सत्त्वे प्रसीदति एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते विद्यते हृदयग्रन्थे छद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्टो एवात्मनीश्वरे अतो वेकवयो नित्यं भक्तिं परमयामदा वासुदेवे भगवती कुर्वन्त्यात्मप्रसादिनीं सत्त्वं रजस्तमेति प्रकृतिर्गुणास्ते युक्तः परपुरुषैकयाश्च दत्ते स्तत्यादय हरिवरिञ्च हरेति संज्ञाश्रयांसि तत्र खलु तत्र न तनो नृणां स्युः पार्थिवादारुणो धूमस्तस्मादग्निस्त्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वं यद्ब्रह्मदर्शनं भेजरे मुनयोथाग्रे भगवन्तमदोक्षयं सत्त्वं विशुद्धं क्षेमाय कल्पन्ते येन तानि मुमुक्षवो घोररूपान् हित्वा भूतपतिनः नारायणकलाशान्त भजन्ति येन सूयव रजस्तमः प्रकृतया समशीला भजन्ति वे पितृभूतप्रजेशादीन् श्रियेश्वरे प्रजेप्सवः वासुदेवपरा वेदा वासुदेवपरा मखा वासुदेवपरा योगा वासुदेवपरा क्रिया वासुदेवपरं ज्ञानं वासुदेवपरं तपः वासुदेवपरो धर्मो वासुदेवपरा गतिः स एवेदं ससृजाग्रे भगवानात्ममायया सदसद्रूपया चाशो गुणमय्या गुणो विभुः तया विलसति स्वेषु गुणेषु गुणवानिव अन्तः प्रविष्टा भाति विज्ञानेन विजृम्भितः यथा यभ्यतोपनिषदारुष्वेकस्योनिषु नानेव भाति विश्वात्मा भूतेषु च तथापमान् असौ गुणमयैर्भावैर्भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष तत्त्वेन लोकान् वैश्लोकभावना लीलावतारानुरतो देवतिर्यङ्गादिषु जय श्रीमद्भागवते महापुराणे पारमहंस संहितायां प्रथमस्कन्धे नैमिषोपाख्याने द्वितीयोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरसङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय अथ तृतीयोऽध्याय श्रीसूतवाच जगृहे पौरुषं रूपं भगवन्महदादिभिः सम्भूतं षोडशकलमादो लोकस्य शिक्षया यस्यां वशिष्यानस्य योगनिद्रामितन्वतः नावृतां वजादासे ब्रह्मा विश्वसजाम्पति यस्यावयव संस्थाने कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्तितं पश्यन्ततो रूपमदभ्रचक्षुषा सहस्रपादोरुभजाननाद्भुतं सहस्रमूर्धश्रवणाक्षनाशकं सहस्रमौल्यं वरकुण्डलोलसत् एतन्नानावताराणां निधानं बीजमभ्यं यस्यां संसेन सज्ज देवतर्यं नरादयः स एव प्रथमं देव कौमारं सर्गमास्ततः चचारदुश्चरं ब्रह्म ब्रह्मचर्यमखण्डितं द्वितीयं तु भवायाश्च रसातलगता महि उद्धरिश्चन्नपादत्त यज्ञेश स्वकरं बभूव तृतीयं ऋषिसर्गं च देवर्षित्वमपेत्य स तन्त्रं सात्वतमाचष्ट निष्कर्यं कर्मणामितः तुरीयधर्मकलासर्गे नरनारायणावृषे भृत्वात्मोपशमोपेतमकरोद्दुश्चरं तभः पंचमः कपिलो नाम श्रद्धेश कालविप्लुतं प्रोवाचासुरये सांख्यं तत्त्वग्रामविर्णयं षष्ठे अत्रैरपत्युत्तम मृतः प्राप्तो न सूय आन्यक्षकी मलर्गाय प्रह्लादादिभ्यो उचिवान् ततः सप्तमाकुत्यां रुचैर्यज्ञोऽभ्यजायते स यामाद्य सुरगणैरपात् स्वायं भवान्तरम् अष्टमी मेरुदेव्यां तु नाभिर्जातरुक्रम दर्शयन् ब्रह्मधीराणां सर्वाश्रवणमस्कृतं ऋषिभिर्याचतोभिज नवं पार्थिवं बभो दुग्धे मामोषधीर्विप्रास्तेनायं सर्वोत्तमः रूपं स जगृहे मात्स्यं चाक्षुषो दधि संप्लवे नाभ्यारोपमहिमय्यामपाद्यपश्वतं वनं सुरासुराणामधिं मध्नतां मन्दराचलं दद्धे कमठरूपेण पृष्ठे एकादशे विभुः धान्वन्तरं द्वादशं त्रयोदशमेव च अपायासुरानन्या मोहिन्या मोहयन् श्रियः चतुर्दशं नारसिंहं बिभ्रद्यत्येन्द्रमूर्जितं जदारकरजैर्वक्षे श्रीरकां कटकृद्यता पंचदशं वामनकं कृत्वा कादध्वरं बले पदत्रयं याचमानः प्रत्यादित्सश्रीविष्टपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रिहोनपान् त्रिसप्तकृत्य कुपितो निक्षत्रामकरोन्महीं सततः सप्तदशे जातः सत्यवत्यां पराशरा चक्रे वेदितरो शाखा दृष्ट्वा पुंसोल्पमेधसा नरदेवत्वमापन्न सुराकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्याण्यतः परमेकोनविंशतिमे विष्णुषु प्राप्य जन्मनि रामकृष्णावति भुवो भगवान् हरदद्भरं ततः कलो संप्रवृत्ते सम्मोहाय सुरद्वशां वृद्धो नाम्ना जनसुतः कीकटेषु भविष्यति अथासो युगसन्ध्यायां दस्युप्रायेषु राजसु जनता विष्णुयशसो नाम्ना कल्किर्जगत्पति अवताराय संख्येया हरे सत्त्वनिधिर्दजा अथाविदासनाकुल्या सरसस्यु सहस्रसरस्यो मनवो देवा मनुपुत्रा महोजसा कलासर्वहरिरेव स प्रजापतेस्तथा
एते चांसकलापुंस कृष्णस्तु भगवान् स्वयमिन्द्रारभ्याकुलं लोकं ऋणयन्ति युगे युगे जन्म गुह्यं भगवतो य एतत्प्रयतो नरः सायं प्रातर्गुणन् भक्त्या दुःखग्रामाद् विमुच्यते एतद्रूपं भगवतो य-रूपस्य चदात्मनः मायागुणैर्व्रजतं महदादिभिरात्मनि यथा नभसि मेघो रेणुर्वा पार्थिवो निले एवं दृष्टुरिदस्वत्वमारोपितमबुद्धिभिः अतः परं यदव्यक्तमग्र्यूढमभ्यूढगुणव्यूहतम् अदृष्ट्वा श्रुतवत्सत्वात् स्वजीवो यत्पुनर्भव यत्रेमे सद्रूपै प्रतिषिद्धे स्वसंविदा अविद्यायात्मनि कृते कृते तद्ब्रह्मदर्शनं यद्येषो परता देवी माया वैशारदीमती सम्पन्न एवेति विदुर्महिम्नि स्वयमहीयते एवं जन्मानि कर्माणि यकर्तुरजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि यत्पते सवायदं विश्वममोगलीलसृजत्यवत्यत्य न सज्जतेऽस्मिन् भूतेषु चान्तर्हितात्मतन्त्र साड्वर्गिकं जिग्रतिषड्गुणेश न चास्य कस्य निपुणेन धातुरवेति जन्तुकमनीषौति नामानि रूपाणि मनोवचो विसन्तन्मतो नटचर्या विभाग्य सवेद धातुपदवीं परस्य दुरन्तवीर्यश्रद्धाङ्गपाणे यो मायया सन्ततयानुवृत्त्या भजेत तत्पाद सरोजगन्धम् अथेह धन्या भगवन्त इत्थं यद्वासुदेवेऽखिललोकनाथे कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूय परिवर्त उग्र इदं भागवतं नाम पुराणं ब्रह्मसंहितम् उत्तमश्लोकचरितं चकार भगवान् ऋषि निःश्रेयसाय लोकस्य धन्यं सुस्थैनं महत इदं ग्रहयामास सुतमात्मपताम्बरं सर्ववेदेतिहासानां सारं समुद्रतं सतु संश्रावयामास महाराजं परीक्षितं प्रायोपविष्टं गङ्गायां परीतं संवर्षवि परमर्षवि कृष्णे सुधामोपगते धर्मज्ञानादिभिः स कलौ नष्टदृशामेष प्राणार्को धुनोदितः तत्र कीर्तयतो विप्रशैर्भूरिते स अहं चादिगमं तत्र निविष्टस्तदनुग्रहात् स्वयं श्रावयिष्यामि यथाधीतं यथामति जय श्रीमद्भागवते महापुराणे पारमसंहितायां प्रथमस्कन्धे नैमिषोपाख्याने तृतीयोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय श्रीगोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्नहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय। चतुर्थोऽध्याय व्यासवाचीति ब्रुवाणं संस्तूयं मुनीनां दीर्घसत्राणां वृद्धकुलपतिसूतं बृहद्वच शौनको ब्रवीत्। श्रीशौनकोवाच सूत महाभाग वदनो वदतां वर कथां भागवतीं पुण्यां यदा भगवास्योक कस्मिन् युगे प्रवृत्तेयं स्थाने वाक्येन हेतुना कुतः सञ्जरतः कृष्ण कृतवान् संगतां मुनि तस्य पुत्र महायोगिन् समदृङ् निर्विकल्पक एकान्तमतिरुन्निद्र गूढो मूढवेते दृष्ट्वानुयान्तं मृषमाप्तजमप्यनग्नं देव्यो रिया परिदधुर्न सदस्य चित्रं तद्वीक्ष्य पृच्छति मनोजगदस्तवास्ति श्रीबिम्बदानतो सदस्य विविक्तदृष्टे कथमालक्ष्यते पौरे सम्प्राप्त गुरुजाङ्गरान् उन्मत्तमूकजडवद्विचरन् गजसाभे कथं वा पाण्डवेयस्य राजर्षिमुनिना सह संवादः समभूत्तात् यत्रैष सात्वतीव श्रुति स गोदो न मात्रं हि गृहेषु गृहमेदिनाम् अवेक्षते महाभागस्तीर्थि कुर्वन् सदाश्रमम् अहिमन्यसदं सूतः प्राहुर्भागवतोत्तमां तस्य जन्म महाश्चर्यं कर्माणि च गृणीः स सम्राट् कश्यवाहेतो पाण्डूनां मानवर्धन प्रायोपविष्टो गङ्गायामनादृत्य धराट्श्रियं नमन्ति यत्पादनिकेतमात्मनः शिवाय वानीय धनानि शत्रव कथं सबीरः श्रियमङ्गदस्तजां युवे शतोस्त्रष्टुमहो महासुभिः शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जना जीवन्ति नात्मार्थमसौ पराश्रयं मुमोच निर्विद्य कुतः कलेवरं तत्सर्वं न समाचक्ष्व पृष्ठो यदि कञ्चन मन्युत्वां विषये वाचं स्नातमन्यत्र छान्दसा श्रीशुतोवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातः पराशराद्योगी वासभ्यां कलया हरे स कदाचित् सरस्वत्या उपस्पृश्य जलं शुचि विविक्तदेशासीन उदिते रविमण्डले पराप्रज्ञ सुरेशी कालेनाव्यक्तरङ्गसा युगधर्मव्यतिकरं प्राप्तं भुवि युगे युगे भौतिकानां च भावानां शक्तिरासं च तत्कृतम् अश्रद्धानान्निः सत्त्वा दुर्मेधान्विसदायुष दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यदध्योहितममोघद्रेक् चातुर्होत्रं कर्म शुद्धं प्रजानां वीक्ष्य वैदिकं विदधाद्यज्ञसन्त्यप्त्य वेदमेकं चतुर्भुजं ऋग्यजुसामथर्वाख्या वेदश्चत्वारोद्धृताः इतिहासपुराणं च पञ्चमो वेदोच्यते तत्र वेदरपैलसामगो जैमिनीकविवेशम्पायन एवैको निष्णातो यशामतः अथर्वाङ्ग्रसामासीत् सुमन्त्रोदारुणो मुनि इतिहासपुराणानां पितामहे रोमहर्षणत एतऋषयो वेदं स्वं संव्यश्चन्नेकधा शिष्ये प्रशिष्ये तत्शिष्यैर्वेदास्ते शाखिनो भवत् त एव वेदा दुर्मेधैर्धायन्ते पुरुषैर्यथा एवं चकार भगवान् व्यास कृपणवत्सल स्त्रीशूद्रद्विजबन्धूनां त्रयीन श्रुतिगोचरा कर्मश्रेयसि मूढानां श्रेय एवं भवेदिह इति भारतमाख्यानं कृपया मुनिना कृतम् एवं प्रवृत्तस्य सदा भूतानां श्रेयसि द्विजा सर्वात्मकेनापि यदा नातुष्यद्हृदयं तदा नाति प्रसीदहृदयः सरस्वत्यास्तटेषु च वितर्कयन् विविक्तस्थ इदं प्रोवाच धर्मवेद्धृतवृत्तेन मया छन्द्यांसि गुरुभोग्नयः मानिता निर्व्यलीकेन गृहीतं चानुशासनं भारतव्यपदेशेन याम्नायर्थस्य दर्शितः दृश्यते यत्र धर्मादि स्त्रीशूद्रादिभिरप्युत तथापि पतमेदेयो यात्मा चैवात्मना विभुः
आसंपन्न वा भाति ब्रह्म वर्चस्य सत्तमः किं वा भागवता धर्मा न प्रायेण निरूपिता प्रिया परमहंसानां न त एव यच्चत प्रियाः तस्यैवं किलमात्मानं मन्यमानस्य गद्यत कृष्णस्य नारदोऽभ्यागादाश्रमं प्रागुदाहतं तमभिज्ञा सहसा प्रत्युत्थायागतं मुनेः पूजयामास विधिवन्नारदं सुरपूजितं जय जय श्रीमद्भागवते महापुराणे पारमहंससंहितायां प्रथमस्कन्धे नैमिषोपाख्याने चतुर्थोऽध्यायः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्नहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय। पंचमोऽध्याय। सूतवाच तदं सुखमासीनोपासीनं बृहत्सभा देवर्षि विप्रर्षिं वीणापाणि स्मयन्निव। श्रीनारदवाच पाराशर्य महाभाग भवतः कच्चिदात्मना परितुष्यति शरीर आत्मा मानसेव वा जिज्ञासतं स्वसम्पन्नमपि ते महदद्भुतं कृतवान् भारतं यस्त्वं सर्वार्थपरिबृंहतं जिज्ञासतमधीतं च यत्तद्ब्रह्म सनातनम् अथापि शोचस्यात्मानम् अकृतार्थेव प्रभो व्यासवाच अस्त्वैव मे सर्वमिदं त्वयोक्तं तथापि नात्मा परितुष्यते मे तन्मूलमव्यक्तमगाधबोधं पृच्छामहे त्वात्मभात्मभूतं सवे भवान् वेद समस्तगुह्यमुपासतो यत्पुरुषः पुराण परावरेशो मनसे विश्वं सृजत्यपत्यत्यति गुणैरसङ्गतं पर्यटन्यर्कैवत्रलोकीमन्तश्चरो बाहिरवात्मसाक्षी परावरे ब्रह्मणि धर्मतो व्रते स्नातस्य मे नूनमलं वचक्ष्व। श्रीनारदवाच भवतानुदप्रायमिशो भगवतोमलं येनैवासुनदश्येत मन्ये तद्दर्शनं खिलं यथा धर्मादयश्चार्थः मुनिवर्यानुकीर्तिता न तथा वासुदेवस्य महिमायेन वर्णितः न यदवतश्चत्र पदं हरेरेशो जगत्पवित्रं प्रगणीतकरचित् तद्वायसं तीर्थमशन्ति मानसानि यत्र हंसा निरमन्त्यशिक्षया तद्वाग् विसर्गो जनताकविप्लवो यस्मिन् प्रतिश्लोकमवध्यवत्यपि नामान्यनन्तस्य शृङ्गतानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यमप्यच्युतभावर्जितं न शोभते ज्ञानबलं निरञ्जनं कुतः पुनः स्वस्वदभद्रमीश्वरे न चार्पितं कर्म यदप्यकारणम् अथो महाभाग भवानुमोगतिर्सुचिस्रवा सत्यरतो धृतप्रतौरुक्रमश्चाखिलबन्धमुक्ते समाधिनानुस्मरतद्विचेष्टतं ततोऽन्यथा किञ्चन यद्विवक्षत पृथक् दृशस्तत् कृतरूपनामवि न कुत्रचित् क्वापि च दस्थतामतिर्लभेत वातः ननोरिवास्पदम् जुगुप्सतं धर्मगतेऽनुशासतः स्वभावरक्तस्य महान् व्यतिक्रमः यद्वाक्यतो धर्म इतीतरस्ततो न मन्यते तस्य निवारणां जनः विचक्षणोऽस्यारतिवेतं विभुरनन्तपारस्य निवृत्ततः सुखं प्रवर्धमानस्य गुणैर्नात्मनः सतो भवान् दर्शय चेष्टतं विभो त्युक्ता स्वधर्मं चरणाम्बुजं हरेर्वजन्न पक्वतपदे ततो यदि यत्र क्व बाभद्रं भूतमस्य किं को वार्थ आप्तो भजतां स्वधर्मतः तस्यैव हेतु प्रेतेत कोविदो न लभ्यते यद्भ्रमतामपर्युदः तल्लभ्यते दुःखवदन्त्यतः सुखं काले सर्वत्र गभीरंगसा नवे जनो जातु कथंचनाव्रजन् मुकुन्द सेव्यन्नवदंग संस्कृतिं स्मरन् मुकुन्दाङ्ग्रपगृहणं पुनः विहातुमिच्छेन रसग्रहो यत इदं विश्वं भगवान् वेदरो यतो जगत्स्थानरोदे सम्भ्रमा तद्भि स्वयं वेद भवा तथापि वै प्रादेशमात्रं भवत प्रदर्शितं त्वमात्मनात्मानमवेह्यमोगदृक्परस्य पुंसां चरता परमात्मनः कलाम् अजं प्रजातं जगतः शिवायत यन्महानुभावाभ्युदयो दिगण्यताम् इदं हि पुंसस्तपसा सुतस्य वा सृष्टस्य सूक्तस्य च बुद्धिवृत्तयो अविच्युतोऽर्थकैर्निरूपितो यदुत्तमश्लोकोणानुवर्णनम् अहं पुरातीत भवे भवं मुने दास्यास्तु कस्याश्चन वेदवादिनां निरूपितो बालक एव योगिनां शुश्रूषणे पापृशनिर्विक्षतां ते मय्यपेता अखिलचापलेर्भगे धान्ते धृतक्रीडनकेऽनुवर्तिनि चक्रुः कृपां तद्यद्यपि तुल्यदर्शना शुश्रूषमाणे मुनयोल्पभाषिणि उच्चिष्टलेपानुमोदितो द्विजे सत्कृस्म भञ्जे तदपास्तकिल्विष एवं प्रवृत्तस्य विशुद्धचेतसो स्तद्धर्म एवात्मरुचि प्रजायते तत्रान्वहं कृष्णकथा प्रगायता मनोग्रहेण शृण्वं मनोहराः ता श्रद्धयामेनुपदं विशृण्वत प्रिय श्रवशङ्गममावद्रुचि तस्मिस्तदा लब्धरुचैर्महात्मने प्रियश्रवस्यास्खलितामतिर्मम ययाहमेतत् सदसस्त्वमायया पश्ये मयि ब्रह्मणि कल्पितं परे इत्थं शरत्प्रावृषिकाभृतुहरिर्विशृण्वतो मेन स्वं यशोमलं सङ्कीर्तमानं मुनिभिर्महात्मनि भक्तिप्रवृत्तात्मजरस्तवो महा तस्यैवं मेनुरक्तस्य प्रसृतस्य तेन स श्रद्धानस्य बालस्य दान्तस्यानुचरस्य ज्ञानं गुह्यतमं यत्तत् साक्षात् भगवतोदितम् अन्ववोचन गमिष्यन्त कृपया दीनवत्सलाः येने बाहं भगवतो वासुदेवस्य वेदस मायानुभावमवितं येन गच्छन्ति तत्पदम् एतत् संसूचितं ब्रह्मस्तापत्रय चिकित्सतं यदीश्वरे भगवती कर्म ब्रह्मणि भावितम् आमयो यस्य भूतानां जायते येन सुब्रत तदेव यमयं ब्रह्मद्रव्यं न पुनाति चिकित्सतम् एवं नृणां क्रियायोगा सर्वे संस्कृति हेतवः त एवात्मविनाशाय कल्पन्ते कल्पितापरे यदत्र क्रियते कर्म भगवत्परितोषणं ज्ञानं यत्तदीनं भक्तियोगसमन्वितं कुर्वाण यत्र कर्माणि भगवत्सक्षया सकृत् गृह्णन्ति गृह्णकर्माणि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्यन्मानिरुद्धाय नमः संकर्षणाय च इति मूर्तिविधानेन मन्त्रमूर्तिममूर्तिकं जयते यज्ञपुरुषं स सम्यक् दर्शनपमान् इमं स्वनिगमं ब्रह्म न वेत्त्यमतनुष्ठितम् अदान्मे ज्ञानमैश्वर्यं स्वस्मिन् भावं च केशव त्वमप्यदव
त्वमप्यदभ्य श्रुतविश्रुतं विभो समाप्यते येन विदां भवोत्सितम् आख्यायि दुःखैर्मुहुरर्दितात्मनां संक्लेशनिर्वाण वसन्ति नान्यथा। जय जय श्रीमद्भागवते महापुराणे पारम संहितायां प्रथमस्कन्धे व्यासनारद संवादे पंचमोऽध्यायः। श्रीराधा गोविन्दचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्हं नर संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओम नमो भगवते वासुदेवाय। षष्ठोऽध्याय सूतवाच एवं न शम्य भगवान् देवर्षे जन्म कर्म च भूय पप्रच्छतं ब्रह्मन् व्यास सत्यवती सुत। व्यासवाच भिक्षुभिर्विप्रवसते विज्ञानादेष्टभिस्तव वर्तमान वयस्यादे ततः किं करोत् भवान् स्वायं भोगया प्रत्यावर्तितं ते परं वयः कथं चेदमतस्राक्षे काले प्राप्ते कलेवरं प्राक्कल्पविषयामेतां स्मृतं ते सुरसत्तमा नैवेश विबधात् काल एष सर्वानिराकृतिः। नारदवाच भिक्षुभिर्विप्रवसते विज्ञानादेष्टभिर्मम वर्तमान वयस्यादे तदेतदकारशम् एकात्मजा मे जननी योषन्मूढ़ा च किंकरी मय्यात्मजेनन्यगतो चक्रे स्नेहानुबन्धनं शाश्वतन्त्रान् कल्पासीद् योगक्षेमं ममेच्छति ईशस्यैव शे लोको योषादारुमयि यथा अहं तु तद्ब्रह्मकुले उषीवांस्तदपेक्षया दिग्देशकालाव्युत्पन्नो बालकः पञ्चहायन एकदा निर्गतां गेहादिहन्तीं निशकां पथि सर्पो दशत्पदा स्पृष्टः कृपणां कालजोयत तदा तदहमीशस्य भक्तानां समभीप्सत अनुग्रहं मन्यमानः प्रातिष्ठं दशमुत्तरां स्फीताञ्जनपदास्तत्र पुरग्रां वजाकरान् खेटखर्वटवादीश्च वनान्युपवनानि च चित्रधातुविचित्राद्रेण्यभवग्न भजद्रमाञ्जलाशयन् जीवजलानलिनी सुरसेविता चित्रस्वने पत्ररथेर्बिभ्रमद्भ्रमरश्रियः नलवेणुसरस्तम्बुकुशकीचकगैवरम् एक एवाति यातोऽहमद्राक्षं विपिनं महत् घोरं प्रतिभयाकारं व्यालोलूकशवाजरं परिश्रान्तिरदयात्माहं तट्परीतो विवक्षतः स्नात्वा पीत्वा हृदे नद्य औपस्पृष्टो गतश्रमः तस्मिन्निर्मनुजेरण्ये पिप्पलोपस्थास्थितः आत्मनात्मानमात्मस्थं यथाश्रुतमचिन्तयं ध्यायतश्चरणाम्भोजं भावनिर्जितचेतसा औत्कण्ठ्यश्रुकलाक्षस्य यद्यासीन्मयि शनैर्हरि प्रेमातिभरनिर्भन्न पुलकाङ्गो वृतः आनंद संप्लवेलीनो नापश्यम अभयं मुने रूपं भगवतो यत्तन्मनः कान्तं सुचापहम् अपश्यं सहसोत्तस्ते वैक्लव्याधर्मनाय वा दिदिक्षुस्तदं भूय प्रणिधाय मनोरिधि वीक्षमाणोऽपि नापश्यमपि तृप्तवादुर एवं यतन्तं विजने मामाह गोचरोगिरां गम्भीरशिक्षणया वाचा स्वच प्रसमयन्नव हन्तास्मिन् जन्मनि भवान् मां द्रष्टुमिहारति अविपक्वकषायणं दुर्दशोऽयं कुयोगिनां सकृति यद्दशदं रूपम् एतत्कामाय तेन मत्कामशनके साधुस्रवान् मुञ्जति यच्छान् सत्सेवया दीर्घयाते जाता मे दृढामति हित्वा पद्यमं लोकं गन्त्वा मज्जनतामसि मतिर्मयि न पद्येयं न पपद्येत करिचित् प्रजासर्गनिरोधेऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्तो पररामतन्महद् भूतं नभो लिङ्गमलिङ्गमीश्वरम् अहं च तस्मै मतां मह्यसे श्रीष्णावनामं विदधेनुकम्पिता नामान्यनन्तस्य तत्र पठन् गृहाणि भद्राणि गतानि च स्मरन् गां पर्यटस्तष्टमनागतस्प्रकालं प्रतीक्षन् विमतो विमत्सरः एवं कृष्णवते ब्रह्मन् असक्तश्यामलात्मनः कालः प्रादुर्भूतकाले तडित्सौदामनि यथा प्रयुज्यमाने महितां शुद्धं भागवतीं तनुम् आरब्धकर्मनिर्माणो न्यपतत्पाञ्च भौतिककल्पान्तितमादाय शयाने विश्वदन्नुतः शशयेशोरनुप्राणं विवशेऽन्तरहं विभो सहस्रयुगपर्यन्ते उत्थायेदं सरिक्षत मरीचिमिश्राऋषय प्राणेभ्योऽयं चग्निरे अन्तर्वेशलोकास्मिन् पर्यम्यस्कन्दितव्रत अनुग्रहान् महाविष्णोरभिघातगतिः क्वचित् देवदत्तामिवाम्बीणां स्वरब्रह्मविभूषितां मूर्छयित्वा हरिकथां गायमानश्चराम्यहं प्रगायत स्ववीर्याणि तीर्थपादप्रियस्रवाः आहूत इव मे शीघ्रं दर्शनं याति चेतसि एतद्ध्यातुरचित्तानां मात्रा स्पर्शेच्छयामुः भव सिन्धुप्लवो दृष्टो हरिचर्य अनुवर्णनम यमादिभिर्योगपथे कामलोभतो मुहो मुकुंद सेवा यद्वत् तथाध्यात्मान साम्यति सर्वं तदमाख्यातं यत्पृष्टोऽहं त्वया नघ जन्मकर्मरहस्यं मे भवतश्चात्मदूषणं। श्रीसुतवाच एवं सम्भाष्य भगवन्नारदो व्यासवीसुतम् आमन्त्र वीणां रणयन् ययो यादृच्छको मुनि अहो देवर्षिधन्यं यत्कीर्तिं सारङ्गधन्यो न गायनमाद्यन्नदं तन्त्र्यारमयन्त्यातुरं जगत्। ओं जय श्रीमद्भागवते महापुराणे पारमसंहितायां प्रथमस्कन्धे व्यासनारदसंवादे षष्ठोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।
ओम नमो भगवते वासुदेवाय। अथ सप्तमोऽध्याय। श्रीशुकवाच निर्गते नारदे सूत भगवान् बादरायण श्रुतमासद विपरीतं ततः किं करोत् विभुः। श्रीसुतवाच ब्रह्म नद्यां सरस्वत्याम् आश्रमः पश्चिमे तटे शम्या प्रासति प्रोक्त ऋषीणां सत्रवर्धन। तस्मिन् स्वाश्रमे व्यासो बद्रीखण्डमण्डते आसीनोपवस्पृश्य प्रणिदद्यो मनः स्वयं भक्तियोगेन मनसि सम्यक् प्रणीते मलया पश्यत् पुरुषं मायां च तदुपाश्रयं या सम्मोहितो जीव आत्मानं त्रिगुणात्मकं परोऽपि मनुतेनर्थं तत्कृतं च विपद्यते अनर्थोपशमं साक्षात् भक्तियोगमदोक्षजे लोकस्य जानतो विद्वान् चक्रे सात्वतसंगतां यस्यां वै श्रूयमाणायां कृष्णे परमपुरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापहा ससंगतां भागवतीं कृत्वानुक्रम्य चात्मजं सुखमध्यापयामास निवृत्तिनिरतं मुनिः। श्रीशौनकोवाच सवे निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कश्यपा बृहति मेताम् आत्मारामः समभ्यसत्। सूतोवाच आत्मा रामश्च मुनयो निर्ग्रन्थाय प्रक्रमे कुर्वन्त्यः तु किं भक्तिमित्थं भूतगुणो हरेर्गुणाक्षिप्तमतिर्भगवान् बादरायणी अध्यगान् महदाख्यानं नित्यं विष्णुजनप्रियः पारीक्षितोऽधराजर्षि जन्मकर्मविलापनं संस्थां च पाण्डुपुत्राणां भक्षे कृष्णकथोदयं यदा मृधे कौरवसञ्जयानां वीरेष्वथो वीरगतिं गतेषु बृकोदरा विद्धगदा विमर्शे भग्नोरुदण्डे धृतराष्ट्रपुत्रे भर्तु प्रियं द्रोणीति स्म पश्यन् कृष्णासतानां सपदां सरांसि उपाहरद्विप्रियमेव तस्य जुगुप्सितं कर्म व्यगर्हयन्ति माता शिशूनां निधनं सदानां निशम्य घोरं परितप्यमाना तदा रतद्बाष्पकलाकुलाक्षि तां सान्त्वयन्नाह किरीटमाली तदा सशस्ते प्रमजामि भद्रे यद्ब्रह्मबन्धो शिर आततायिन गाण्डीवमुक्तिर्विशिखैरुपाहरे त्वाक्रम्य यत्स्नाय शशिदग्धपुत्रा इति प्रियाम्बल्गु विचित्रजल्पे ससान्त्वयत्याचतमित्रसूत अन्वाद्रबद्धं शतयुग्रधन्वा कविद्वजो गुरुपुत्रं रथेन तमापतन्तं स विलक्ष्य दूरात् कुमारोद्विग्नमना रथेन पराद्रवत् प्राणपरीप्सुरव्यां यावद्गमं रुद्रभयाद्यथार्घ यदा शरणमात्मानमेक्षत श्रान्तभाजनम् अस्त्वं ब्रह्मशरोमेने आत्मत्राणं ध्वजात्मनः अथोपस्पृश्य शैलं सन्ददे तत्समाहित अजानशत्रु अजानन्नपसंहारं प्राणकृच्छोपस्थिते ततः प्रातष्कृतं तेज प्रचण्डं सर्वतोदिशं प्राणापदमभिप्रेक्ष्य विष्णुं जिष्णुर्वा अर्जुनवाच कृष्ण कृष्ण महाबाहो भक्तानां भयंकर त्वमेको दह्यमानानाम् अपवर्गोऽस्मि संस्कृते त्वमाद्य पुरुषः साक्षादीश्वरः प्रकृते पर मायां विदश्य जशक्त्या कैवल्ये स्थितात्मनि स एव जीवलोकस्य माया मोहित चेतस विदस्य स्वेन वीरेण श्रेयो धर्मादिलक्षणं तथायं चावतारस्ते भूभारजीर्षया स्वानां चानन्यभावानाम् अनुध्यानाय च सकृत्किमिदं सुत्कुतो वेति देवदेव न वेद्म्यहं सर्वतोमुखमायाति तेजः परमदारुण। श्रीभगवानुवाच वेत्थेदं द्रोणपुत्रस्य ब्राह्मम् अस्त्रं प्रदर्शितं नैवासो वेदि संहारं प्राणपादोपस्थिते नश्यान्यतमं किञ्चिदस्त्रं प्रत्यवकर्षणं जैवस्त्रतेज उन्नद्धम् अस्त्रज्ञो यस्त्रते सा श्रीसुतवाच श्रुत्वा भगवता प्रोक्तं फाल्गुनः परवीरः स्पष्टवापस्त्वं परिक्रम्य ब्राह्म्यं ब्राह्मणाय सन्दधे संहत्यान्योन्यमुभयोस्तेजसी सरसंवृते आवृत्य रोदसीकं च बभ्रधातेर्कविन्भवे दृष्ट्वास्त्रतेजस्तु तयोः स्त्रीलोकान् प्रदहन्महत् दह्यमाना प्रजा सर्वा साम्वर्तकमसंशयत् प्रजोपप्लवमालक्ष्यलोकव्यतिकरं च तं मतं च वासुदेवस्य सञ्जहारार्जुनोद्वयं तथा साध्यतरसादारुणं गौतमीसुतं बबन्धामर्षतां राक्ष पशुं रशनया यथा शिवराय निशन्तं दाम्ना बद्ध्वा रिपुं बलात् प्राहार्जुनं प्रकुपितो भगवानं वजेक्षणः मेनं पार्थारक्षित्रातं ब्रह्मबन्धुमिमं जहि योऽसावनागसः सप्तान् अवधीन् शिवालकान् मत्तं प्रमत्तम् उन्मत्तं सुप्तं बालं जड स्त्रियं जडं प्रपन्नं वृथं भीतं न रिपुं हन्ति धर्मवित् स्वप्राणान्यः परप्राणे प्रपश्नात्यघृणखल तद्वदस्तस्य श्रेयो यद्योषाद्यात्यतः पमान् प्रतिश्रुतं च भवता पाञ्चाल्ये शृण्यतो मम आहारस्य शिरस्तस्य यस्ते मानिनिपुत्रः तदसोबध्यतां पाप आतताय्यात्मबन्धुः भरतस्य विप्रियं वीरकृतवान् कुलपांसनः एवं परीक्षता धर्मं पार्थ कृष्णेन चोदितः नेच्छद्वन्द्वगुरुसुतं यद्यप्यात्महनं महान् अथोपेत्यं स्वशिरं गोविन्दप्रियसारथी न्यवेदयत्तं प्रियाय शोचन्ति आत्मजानतान् तथा रतं पशुवत्पाशबद्धं वाङ्मुखं कर्मजुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरोसुते वामस्वभावा कृपया न नाम चोवाच चासन्तश्च बन्धनानयनं सती मुच्यतामेष ब्राह्मणो नितरां गुरुः सरशधनुर्वेदस्य विसर्गोपसंयमः अस्त्रग्रामस्य भवता शिक्षतो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोर्धं पत्न्यास्ते नान्वगाद्वीरसुः कृपिः तद्धर्मज्ञ महाभाग भवद्भिर्गौरवं कुलं वृजनं नारदे प्राप्तं पूज्यं वन्द्यमवेक्षणसः मारोदीदस्य जननी गौतमी पतिदेवता यथाहमृतवत्स्यार्थ रोदिम्यश्रुमुखी मुहुः यै कोपितं ब्रह्मकुलं राजन्येरितमात्मभिः
तत्कुलं प्रदहत्यासु सानुबन्धं सचार्पितं श्रीश्रुतवाच धर्म्यं न्यायं स्वकरणं निर्व्यलीकं समं महाराजा धर्मसुतो याज्ञा प्रत्यनन्दद्वचोब्जाः नकुलः स देवश्च युधानो धनञ्जय भगवान् देवकी पुत्रो ये चान्नय्याश्च योषित तत्राहामर्षतो भीमस्तस्य श्रेयान्मधस्मत न भर्तुरात्मनश्चार्थ योह्यं सुप्ताञ्जशोन्वृथा निशम्य भीमगयितं द्रौपद्याश्च चतुर्भुजा आलोक्यवदनं साक्षुरतमाः प्रसन्नव श्रीकृष्णवाच ब्रह्मबन्धुर्न हन्तव्या तथाैव धारणः मयि वो भयमां नातं परिपायनुशासनं कुरु प्रतिश्रुतं सत्यं यत्तत्स्वान्त्वयता प्रियां प्रियं च भीमसेनाय पाञ्चाल्या मह्यमेव च सूतवाच अर्जुनः सहसाज्ञाय हरेर्हार्दमथासना मणिं जहारमूर्धन्यं द्विजस्व सह मूर्धजं विमुच्य रसनाबद्धं बालहत्या प्रभं तेषा मणिनाहीनं शिवरान् निरपायत् वपनं द्रवणादानं स्थानान्निर्यापणं तथा एष हि ब्रह्मबन्धूनां वधो नान्यस्ति दैहिकः पुत्रशोकातुरा सर्वे पाण्डवाः सह कृष्णया स्वानां मृतानां यत्कृतं चक्रनिर्हरणादिकं। जय श्रीमद्भागवते महापुराणे पारमसंहितां प्रथमस्कन्धे द्रोणिनिग्रहो नाम सप्तमोऽध्यायः। श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्।